रुचिरा द्वितीयो भागः सप्तम वर्गाय संस्कृत पाठ्यपुस्तकम् प्रवाचकः पाठकोपनाम राजीव नयनः एकादशः पाठः समवायो हि दुर्जयः। पुरा एकस्मिन् वृक्षे एका चटका प्रतिवसति स्म। कालेन तस्याः संततिः जाता। एकदा कश्चित् प्रमत्तः गजः तस्य वृक्षस्य अधः आगत्य तस्य शाखां शुण्डेन अत्रोडयत्। चटकायाः नीडं भूवि अपतत्। तेन अण्डानि विशीर्णानि। अथ सा चटका विलपत्। तस्याः विलापं श्रुत्वा काष्ठकूटः नाम खगः दुःखेन ताम् अपृच्छत्। भद्रे किमर्थं विलपसि इति। चटका वदत्। दुष्टेनैकेन गजेन मम संततिः नाशिता। तस्य गजस्य वधे नैव मम दुःखम् अपसरेत्। ततः काष्ठकूटः तां वीणारवा नाम्न्याः मक्षिकायाः समीपम् अनयत्। तयोः वार्तां श्रुत्वा मक्षिका अवदत्। ममापि मित्रं मण्डूकः मेघनादः अस्ति। शीघ्रं तमुपेत्य यथोचितं करिष्यामः। तदानीं तौ मक्षिकया सह गत्वा मेघनादस्य पुरः सर्वं वृत्तान्तं न्यवेदयताम्। मेघनादः अवदत्। यथाहं कथयामि तथा कृतम्। मक्षिके प्रथमं त्वं मध्याह्ने तस्य गजस्य कर्णे शब्दं कुरु। येन सह नयने निमिल्य स्थास्यति। तदा काष्ठकूटः चञ्च्वा तस्य नयने स्फोटयिष्यति। एवं सः गजः अंधः भविष्यति। त्रिषार्तः सः जलाशयं गमिष्यति। मार्गे महान् गर्तः अस्ति। तस्य अन्तिके अहं स्थास्यामि। शब्दं च करिष्यामि। मम शब्देन तं गर्तं जलाशयं मत्वा स तस्मिन्नेव गर्ते पतिष्यति मर्ष्यति च। अथ तथा कृते सः गजः मध्याह्ने मण्डूकस्य शब्दम् अनुसृत्य महतः गर्तस्य अन्तः पतितः मृतः च। तथा चोक्तम् बहूनामप्यसाराणां समवायो हि दुर्जयः। शब्दार्थः। पुरा पहले पुराने समय में शुंडेन सूर से नीडम घोंसले को विशीर्णानि नष्ट हो गए। तमोपेत्य उसके पास जाकर मध्याह्ने दोपहर में निमिल्य बंद करके स्थास्यति रुक जाएगा। स्फोटयिष्यति फोड़ देगा। तृषार्तः तृषा आर्तः प्यास से पीड़ित। गर्तः गड्ढा। तथा कृते वैसा करने पर अनुसृत्य अनुसरण करके पतितः गिर गया मृतः मर गया। चोक्तम च उक्तम और कहा गया है दुर्जयः कठिनता से जीतने योग्य। बहुनामप्यसाराणाम बहुनाम अपि असारा नाम अनेक निर्बलों का समवायः समूह संगठन।